Bagni, you are in mute, Bagni. ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतार वर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्चतनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिग षोडश चापकन्याः। धर्मे त्रयोदश तदौ धृतुषुष्वदां च स्वाहां कविर्भुजिष्य सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मकृतिनी शिशुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदितः कृततुर्य घोषाः पुष्पोत्थरान् प्रभविशुर्नुनुवुत्सुरौ रौघाः दैत्यं सगस्य कवचं कवचैः परीतं सागस्य वत्सर तपः समराभिलव्यैः पर्याय निर्मित तपः समरौ भवन्तौ शिष्टैककङ्कटकममुं जगतां सलीलम् अन्वाचरन्नुपदि पदिशन्नपि मोक्षधर्मं त्वं भ्रातुमान् वदरिकाश्रममध्यवासीः चक्रोत्थते समतपो बलनिरसहात्मा दिव्याङ्गना परिवृत प्रजिघायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्ष विशिखैर्विकसद्विलासैः मुहुरकम्पमुदीक्ष्य च त्वां भीतत्वयाथ जगते मृदु हासभाजा भीत्यालमङ्गलम् मङ्घज वसन्त सुराङ्गनावक मन्मानसन्त्विक जुषध्वमिति ध्रुवानग त्वविस्मयेन परितस्तुवतामथैषां हादस्य यस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदना दयस्ते त्वद्दासिका परिमल किल मोह मापुः तत्तां त्वया च जुगुरुः स्ववासि सर्वासि गर्वशमनिं पुनरुर्वशीं तां दृष्ट्वोर्वशीं तव कथां च निशम्य चक्रः पर्याकुलो जनि महिमावमष्टात् एवं प्रशान्तरमणीय तरावतारात् त्वत्थोऽधिको वरद कृष्ण तनुत्वमेव दक्षस्तु दुरतिलालनया रजोऽन्धक नात्यादृतस्त्वयि च कष्टम शान्तिरासीत् येनौ विरुन्ध स्वत्तनुमेव सर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानीत् क्रुद्धेश मखस्तु कृतशीर्षः देवप्रसादित हरादथ लब्धजीवः त्वत्पूरित क्रतुवर पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायण अवतार वर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।
अथ सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपातनिपृतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितराम भीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगदिः शरणं गता भू अंगे पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीति सुतोधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवत् मुखैरसूया त्वन्मोहिते पितरि पश्यति तारवश्ये दूरं दुरिक्तिनिगतस्य गतो निजाम्बां सोऽपि स्वकर्म गतिसन्तरन्याय पुंसां त्वत्पादमेव शरणं शिशवे शंस आकन्यसोऽपि भवदच्छन निक्षितात्मा मानीनिरेत्य नगरात् किल पञ्चवर्षग सन्दृष्ट नारद निवेदित मन्त्रमार्गग त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिशान्वित वृद्धौ बालस्त्वदर्पितमनः क्रम वर्धितेन नित्ये कठोर तपस्सा किल पञ्चमासान् तावत् तपोबल निरुञ्चवसिते दिगन्ते देवाधितत्वं मुदयत् करुणार्धचेताः त्वत्रूपचित्रसनलीन निलीनमतिः पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शन प्रमद भारतरङ्गितन्तं दृग्भ्यां निमग्नमिव रूप रसायनीते दुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिधरेण तथा दरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भवस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्योच्छिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमी चिरं भवतनुग्रहपूर्णकामः ताते गते च वनमाधृतराज्यभारग यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुत्या शान्त्या प्रसन्न हृदया धन दातु बेता त्वद्भक्तिमेव सुदृढमवृणोन्महात्मा अन्ते भवत् पुरुषनीत विमानयात्रक मात्रा समन् ध्रुवपते मुदितोऽयमास्ते एवं स्वभृत्य जनपालन लोलधिस्त्वं वातालयाधिप निरुन्धि ममावयोगान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टादशं दशकं ऋतुचरितवर्णनम् जातस्य ध्रुवकुल एव
तुङ्गकीर्तेः अङ्गस्य व्यजनीसुतस्तवेन नाम तद्दोषव्यतीत मतिस्तराजवर्यः त्वत्पादे निहितमना वनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनक पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्य प्रोत्सीत् सम्प्राप्ते हितकथनाय तापसौभे मत्थोऽन्यो भुवन त्वत्तिर्न कक्षनेति त्वन्निन्दावचन पुरा परो मुनीश्वरैस्तैः शापाग्नौ शलभत शामनायिरेणक तन्नाशात् खलजनभीरु कैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्तागे परिमथिता तदोरुदण्डातृदो दोदण्डे परिमथिते त्वमाविराशीः विख्यातः पितृरिति तापसोपदिष्टैः सूताद्यैः परिणुत भावि भूरि वीर्यः वेनात्या कबलित सम्पतन् दरिद्रीम् आक्रान्तान् निजधनुषा सा समामकाशीः भूयत्तान् निजकुलमुख्यवत्स युक्तैः देवाद्यैः समुचित चारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभि तनु मधुतुः त्वम् आत्माने यजति मुखैस्त्वयि त्रिधामन् आरब्धे सततमवाजिमेधयाघे स्पर्धालुशतमक येत्यनीचवेशः कृत्वाश्वन्तवन्तनयात् पराजितो भूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषौ रुद्धानि कमलभवे क्रतौ समाप्तौ साक्षात् त्वं मधुरिपुमैक्षतात्वयं स्वं तद्धृत्वं वरमुपलभ्य भक्तिमेकां गङ्गां ते विहितपदः कदापि देव शत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोत्थितं दधानः स्वात्मानं स्वयमघो मगमो वनान्तसेवी तत्तादृक्पृथिवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेकवासिन् इति श्रीमन्नारायणीये ऋतुचरितवर्णनं नाम 18 दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकोनविंशं दशकं प्राचेदशकथानुवर्णनम् पृतोस्तु नप्ता पृथुधर्म कर्मटः प्राचीन बहिर्युवतौ शतऋतौ प्रचेतसो नाम सुचेत सस्तुतान् करुणाङ्गुरानिव पितुस्त्रिवृक्षान् निरतस्य शासनात्
भवत्तपस्याभिरता तशापिते भयोर्नदीं पक्षिममेत्य तत्तडे सरोवरं सन्ददृशुर्मनोहरं तदा भवच्छीतमिदं समागतः भवो भवत्सेवक दर्शनाधृतः प्रकाशमासाद्य पुरः प्रचेदसाम् उपादिशत् भक्ततमस्त्वस्तवं स्तवन् जपन्तस्तममि जलान्तरे भवन्तमासे विशतायुतं समाग भवत्सुखास्वादरसात् रसादमीश्रियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवद्भिः स्वयंहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मथा ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनग विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुतं दच्युधिः प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराद्वराणताः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्र मुतिक्ष कामता अवाप्य कान्तां तनयां महीरुकां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तच्च नाक्षमां प्रयास्यथेथिं यगतो मुदैवतान् तदश्च ते भूतलरोधिनस्त घृदा दहन्तो दृगिनेन वारिताः दुमैक्ष तत्थां धनयामवाप्यताम् त्वदुक्तकालं सुखिनो भिरेनिरे अवाप्य दक्षं च सुदं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथावितः त्वमीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्रादेश कथानुवर्णनं नाम एकोनविंशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ विंशतितमं दशकं ऋषभयोगीश्वर चरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्निध्रराजा दुर्दितोगिनाभिः त्वां दृष्ट्वा निश्चिमध्ये तवैव तुष्टैकृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञत्वतुल्यं सुतमत्स्यमानक स्वयं जनिष्येह निति ब्रुवाणक तिरोधता बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूर्ऋषभाभिधानग अलोकसामान्य गुणप्रभावा प्रभाविता शेषजनप्रमोदक त्वयि त्रिलोकी पृथ्वीराज्यभारं निधाय नाभिः सगमेरुदेव्या तपोवनं प्राप्य भवन्निषेवि
गतः किलानन्द पदं पदन्ते इन्द्रस्त्वत्तदुत्कर्ष कृतादमश्चात् भवश्यनास्मिन् न जना भवश्ये यदा तदा त्वं निजयोगशक्त्या स्ववशमेन व्यदता व्यदधास्वश्रम् जिते जितेन्द्रतं तत्तां कमनीं जयन्तीम् अथोद्वहन्नात्म रताशयोऽपि अजीजनस्तत्र तनूजान् येषां क्षितीशो भरतोऽग्नजन्म ये वा भवन् योगिवरान् भान्ये स्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद्धूषुरभूय मीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वित मुक्तिमार्गं स्वयं गतः पारमगस्य वृत्तिम् अधा जडोन्मत्त पिशाच्चर्यं परात्मभूयोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृष्णां महीनात्मरसाभिलीनः सयूव्रतङ्गो मृगं काकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपं दवाहृदाङ्गपुटकाचले त्वं तापान्ममापाकुरु वाथनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वर चरितवर्णनं नाम विंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम् मध्योद्भवे भुव इलावृतनाम्नि हर्षे गौरीप्रधान वनिता जनमात्रभाजी सर्वेण मन्त्रनुदिभिः समुपास्यमानं सङ्गर्षणात्मक मधीश्वर संश्रये त्वां भद्राश्वनामक इलावृत पूर्ववर्षे भद्रश्रवोभिः ऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देव हयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवश्ये प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवला कृतिमेकशुद्धज्ञानप्रदं नरकरिं भवन्तं वर्षे प्रतीचि ललितात्मनि केतुमाले लीला विशेष ललितात्मित शोभना गम् लक्ष्म्याय प्रजापति सुतैश्च निषेव्यमानम् तस्याः प्रियाय धृतकाम तनुं भजे त्वां रम्येऽह्युदीचि खलु रम्यकनाग्निवश्ये तद्वश्चनाथमनुवर्य सपर्यमानम् भक्तैकवत्सल ममत्सर हत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् पश्यन् हिरण्मय समाह्वयमौतरागम् आसीनमद्रिधृति कर्मठ कामठाङ्गम् संसेवते
पितृगणप्रवरोऽर्यमायम् तं त्वां भजामि भगवन् परिचिन्नयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्यां संसेवितो महितमन्तर नुदिप्रभेदैः दंष्टाग्रगृष्ठगणपृष्ठ गरिष्ठवस्मा त्वं पाहि विघ्ननुत यज्ञ वराहमूर्ते यां यां दिशं भजति किं पुरुषाख्य अश्वे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णु श्रीनारदेन सह भारतकण्ठ मुख्यैः त्वं साङ्ख्य योगनुदिभिः समुपास्यमानः आकल्पकालनिगसाधुजनाभिरक्षी नारायण नो नरसखः परिपाहि भूमन् प्लाक्षेत्ररूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामणिवह्निरूपं क्रौञ्चेम्भुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करणाग्निलोकाः सर्वैर्ध्रुवादिविरुढ प्रकरैर्गैक्ष पृच्छाधिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासु सरुन्धि नरकं मम सिन्धुषायिं पातालमूलभुवि शेष तनुं भवन्तं लोलैककुण्डलविराजि सहस्रशीर्षं नीलाम्बरं धृतहलं भुज काङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्विपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महिषुरपुरा चरन् विभो धर्मपथान् गृगाश्रमी गुरोर्गिराकाननमेत्य दुष्टवान् सुदुष्टशीलाङ्कुलठां मदाकुलां स्वदः प्रशान्तोऽपि तदा हृदां शयः स्वधर्ममृत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तदौ भवन्नाम युते सुते रतिं स मृत्युकाले यमराज किङ्करान् भयङ्करान् श्रीनभिलक्षयन् भिया पुरामनाक्वत् स्मृति वासना बलात् जुहाव नारायण नामकं सुतं दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षर मात्रवैभवात् पुरोभिपेतुर्भवदीय पाश्यताः चतुर्भुजाः पीतपठा मनोरमाः अमुञ्च सम्पाश्य विकश्चतो भटान् विमुञ्चतेत्यरुरुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्य वेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृति
विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यो विदिता व्रतादयक पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवातु निकृन्त द्वित्वदीम् इति प्रभो त्वं पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीनाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्य घौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गतान् इति प्रभो त्वत्पुरुषा बभाषिरे इति रीतैर्याम्य भटैरपाश्रुते भवत्पठानां च गणेति रोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवत्पठैरसौ स्वकिङ्करावेदन शङ्कितो यमः स्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीर्यभृत्यान् शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षक त्वत्सेवनौ व्यधितसर्ग विबुद्धिकामक आविर्बभूवित दतालसदष्टबाहुवो तस्मै वरं तदिच्छन्ताञ्च वधूमशिक्नीं तस्यात्मजात्वयुतमीश पुनः स्वगस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये मुमोच शापम् भक्तोत्तमस्त्वऋषिरनुग्रहमेव नीने शक्त्या ततो दृपिः सृजतः पुलौघान् तौ हि प्रसूनुरथ तस्य स विश्वरूपक त्वत्स्तोत्रवर्णित मजापयदिन्द्रमाझो देवत्वदीयमहिमा खलु जैत्रक प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैक पुत्रमथ तत्र हते सपत्नी शङ्गैर मुह्यतवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदश्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदक्षण विधौ नृपतिर्युङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा दोषाय शेषवपुषो ननुते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम्
तस्मै मृणालधवलेन सहस्रशीर्षा रूपेण बन्धनुति ऋषिब्धगणावृतेन प्रातुर्भवन्न चिरतो नुतिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्घातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स्वरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभ मङ्गजारिम् तं शङ्करं परिहसन्नुमया विषेत्वे निःसम्भ्रमस्त्वयमयाचितशापमोक्षक वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्म तत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रमम पाशगतः पदन्ते त्वत्सेवनेन तिथिरिन्द्र वधोद्यदापि तान् तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे दृष्टाशयन्ति शुभतैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।